हरे कृष्णा। ओम अज्ञान धीमेरांधस्य ज्ञानंजन शलाकया चक्षुरोन्मीलितं येन तस्मै श्री गुरवे नमः। मूकं करोति वाचालं भंगं लंघयते गिरि यत्कृपा तमहं वंदे श्रीगुरुं दिनधारणं। वंदेगं श्रीगुरो श्री उदपतकमलं श्रीगुरुन् वैष्णवांश श्रीरूपं चाक्रजादं सकगणरजनादान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सकगणलिता श्रीविशाखान्विधांश श्रीचैतन्यमनोभीष्टं स्थापितमेन भूतले स्वयं रूपकदा मह्यं ददाति सुभदान्तिकम्। नमो विष्णुपादाय कृष्णप्रस्थाय भूतले श्रीमते भक्तिवेदान्तस्वामिन् इति नामिने। नमस्ते सारस्वतीदेवे गौरवाणी प्रचारिणे निर्विशेषशून्यवादिभाष्यादेशधारिणे। नमो विष्णुपादाय कृष्णप्रस्थाय भूतले श्रीमदे भक्तिसिद्धान्त सरस्वती इति नामिने। श्रीभाष्यभानि देवीदैताय कृपाब्दे कृष्णसम्बन्धविज्ञानदायिने प्रभवे नमः। माधुर्योज्ज्वलप्रेमाद्या श्रीरूपानगभक्तिदा श्रीगौरकरुणासक्ति विग्रहाय नमस्तुते। नमस्ते गौरवाणि श्रीमूतये दीनधारिणे रूपानगप्रतापसिद्धान्तदन्तहारिणे। नमो गौरकिशोराय साक्षाद्वैराग्यमूर्तये विप्रलम्बरशाम्भोरे पादाम्बुजे भुजायते नमः। नमो भक्तिविनोदाय सच्चिदानन्दनामिने गौरशक्तिस्वरूपाय रूपानगवराय ते गौरवीर्भामभूमे स्वं निर्देष्टसज्जनप्रिय वैष्णवसार्वभौमौ श्रीजगन्नाथाय ते नमः। शेधो दर्भनमार्जनं भवमहाधावाग्निनिर्वापनं श्रेयागैरवचन्द्रिकावितरणं विद्यावदो जीवनम् आनन्दाम्बुदिवर्धनं प्रतिपदं पूर्णामृताश्वादनं सर्वात्मा स्नपनं परमजयते श्रीकृष्णसङ्कीर्तनम्। नाम्नामकार्यभगुदानिज सर्वशक्तिस्तत्रार्पिदानि यमिदस्मरणेन काला हेदादृशी तव कृपा भवन्ममाभि दुर्दैवमिदृशमिहा जनिनादुरागः तृणादपि चुनिचेना तदोरपि सहिष्णुना अमानिनामानदेना कीर्तनीयः सदा हरिः। न धनं न जनं न सुन्दरीं कविधाम जगदीशकामये मम जन्मनि जन्मनीश्वरे भवदाद्भक्तिरकैतके त्वयि अयि नन्दतनुजा किङ्करं प्रदिदं मामिषमेव वाम्बुदा कृपया तव पादपङ्कजा श्रितदुरीशदृशमिषन्तया नयनं गलदश्रुधारया वदनं गद्गदारुद्धया गिरा पुलकैनिचिदं मभूकदा धवनामग्रहणे भविष्यति युगायिदं निमेषेण चक्षुषा प्रावृषायिदं शून्यायिदं जगत्सर्वं गोविन्दविरहेण मे आश्लिष्य वा पादरदा विनष्ट मामदर्शनान् मर्महतां करोतु वा यदा तथा वा विददातुलं पडो मद्भ्राणनादस्तसायेव नापरा। सदं निन्दनाम्नां परमं प्रातमितनुते यथा ख्यातं यदं कथं यो शक्यते तद्विग्रहां शिवस्य श्रीविष्णोर्या शुभनामादिसकलं द्याभिन्नं पश्येश कलो हरिणामाहितकराः। गुरुरविज्ञा श्रुतिशास्त्रनन्दनम् अर्थवादः हरिनामनिकल्पनं नाम्नो बलत्यस्य हि पापबुद्धि न विद्यते तस्य यमैहि शुद्धिः। धर्मवृत्त्याहुतादि सर्वः सुभक्रियः सम्यमपि प्रथमः।
अश्रद्धानि उमुक्केऽपि अश्नुवति यशोपतेशा शिवनामभराधा श्रुतेऽपि नाम महात्म्येय या प्रीतिरहितो नरः अहं ममेदि परमो नाम्नि सोऽपि अपराधकृत् अपि प्रमतः कृष्णाकीर्तनगाननर्तनपरो प्रेमामृताम्भो निति धीराधीरजनप्रियो प्रियकरो निर्मत्सरभोचितो श्रीचैतन्यकृपाबराभुविभवो भारावहन्तारको वन्दे रूपसनातनरघुयुगो श्रीजीवगोपालको नानाशास्त्रविचारनैकनिपुणो सद्धर्मसंस्थापको लोकानां हितकारिणो त्रिभुवने मान्यौ शरण्याकरो राधाकृष्णपदारविन्दभजनानन्दे नमत्तालिको वन्दे रूपसनातनरघुयुगो श्रीजीवगोपालको श्रीगौराङ्गगुणानुवन्दनविदो श्रद्धासंवृद्धयन्विदो पापोदापनिकृन्थनौ धनुप्रदां गोविन्दगानामृधै आनन्दामुदिवर्धनैकनिपुणौ कैवल्यनिस्तारकौ वन्दे रूपसनातनरघुयुगौ श्रीजीवगोपालकौ त्वत्पादौ नमशेषमण्डलपतिश्रेणीं सदा तुच्छवत् भूत्वाधीनगणेशकरुणया कौपीनकन्ताशितौ गोपीभावरशाम्बदाब्दिलघरी कल्लोलमग्नौ मुगो वन्दे रूपसनातनौ रघुयुगौ श्रीजीवगोपालगो कूजत्कोकिलहंससारसगणाकीर्णे मयूराकुले नानारत्ननिबद्धमूलवितपा श्रीयुक्तवृन्दावने राधाकृष्णमहनिशं प्रभजत जीवाततौ यौमुढा वन्दे रूपसनातनरघुयुगौ श्रीजीवगोपालको सङ्ख्यापूर्वकनामगाननतिपीकालौ वशानीकृतौ निद्राहारविकारकादिविजितौ शात्यन्तदीनौ च यौ राधाकृष्णगुणस्मृतेर्मधुरिमानन्देन सम्मोहितौ वन्दे रूपसनातनरघुयुगौ श्रीजीवगोपालकौ कुण्डातटे कुळिन्दतनया धीरे चावंसी वटे प्रेमोन्मादवशासशेषदशया ग्रस्तौ प्रमत्तौ सदा गायन्तौ शगदा हरे गुणवरं भावाभिभूतौ मुदा वन्दे रूपसनातनरघुयुगौ श्रीजीवगोपालकौ हे राधे व्रजदेवि केशरलिते हे नन्दशूनो कुता श्रीगोवर्धनकल्पपादपतले कालिन्दीवने कुता गोषन्धाविति सर्वतो विजपुरे खेधैर्महाविह्वलौ वन्दे रूपसनातनरघुयुगौ श्रीजीवगोपालकौ नमो विशुद्धसत्त्वाय हरये हरिमेधसे वासुदेवाय कृष्णाय प्रभवे सर्वसात्मदा नमः कमलनाभाय नमः कमलमालिने नमः कमलभादाय नमस्ते कमलेक्षरा नमः कमलकिञ्जल्कपिसङ्गामलवाससे सर्वभूतानिवासाय नमो ऐक्ष्महि साक्षिणे तुलयामलवेनापि न स्वर्गं न पुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किम् उताशिषः च न अर्धेनापि तुल्ये न स्वर्गं न पुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किम् उताशिषः यत्र नारायणसाक्षात् भवान्यासिनां गतिः संस्तूयते सत्कताशु मुक्तसङ्गैः पुनः पुनः स वैखिलायं पुरुषपुराधनो यायेक आसीत् अविशेषात्मनि अग्रे गुणेभ्यो जगदात्मनि ज्वरे निमिलितात्मन्निसुप्तसत्तेषु स एव भूयो निजवीर्यशोदिता स्वजीवमाया प्रकृतिं शुश्रुक्षतिं नामरूपात्मनि रूपनामानि
विदित्समानो न स शास्य शास्त्रकृत् साभा अयम् यत्पदमत्र सूरयो जितेन्द्रिया निर्जिता मात्तरीश्वराः पश्यन्ति भक्ति उत्कलितामलात्मना नन्व्ये सत्त्वं परिमास्तुतमर्हसि साभा अयम् सखि अनिकितसत्कतो वेदेषु गुह्येषु ह गुह्यवादिभिः या एको ईशो जगत्त्मलीलाय सृजति यवती अतिनत तत्र सच्चदे लद्दासुरमम् इदं बहु सम्भवान्धे मानुष्यमत्तरम् अनित्यम् अपि हधीरः तूनम् यथेतानापतेत् अनुमृत्युयावन् निःश्लेषाया विषया कलौ सर्वदा स्यात् कलिनदह्यमानानामुद्धराय धनुभृता जन्मप्रतामसन्ध्यायं भविष्यति दुविजलये अहं पूर्णो भविष्यामि युगसन्दो विशेषतः मायापूरे नवद्विवे भविष्यामि शशिशुतः कले प्रथामसन्ध्यायं गौराङ्गो अहं हितले बहिरधितले रामे भविष्यामि शशिशुतः कले घोरतमश्चन्न सर्वनाच्छ्रवर्जितान् शशिगर्भे शशम्भूया तरयिष्यामि नारदा कलौ प्रथामसन्ध्यायं हरिनाम प्रदायकः भविष्यति नवद्वीपे शशिगर्भे जनार्दन अहम्येव द्विजाशेषो लीलाप्रच्छुर्य विग्रह भगवद्भक्तरूपेण लोकादक्षामि सर्वथा अहम्येव द्विजाश्रेष्ठो नित्यं प्रच्छन्न विग्रह भगवद्भक्तरूपेण लोकं रक्षामि सर्वदा द्विजाभिविजयत्वं जयत्वं भक्तरूपिणः कलौ सङ्गीर्तनारामे भविष्यामि शचिसुतः कले प्रथामसन्ध्यायं लक्ष्मीकान्तो भविष्यति धुर्ब्रह्मसमीपस्थसन्न्यासिगौरविग्रह नामसिद्धान्तसम्पत्तिप्रकाशनपरायणः कश्चित् श्रीकृष्णचैतन्यनाम लोके भविष्यति कृष्णप्रेमप्रेमभक्तहरिभक्तिप्रदायिनि चैतन्यरूपचैतन्यप्रियचैतन्यरूपिणी नारायणपरा वेदा देवा नारायणाङ्गजः नारायणपरा लोका नारायणपरामकः नारायणपरा परो योगो नारायणपरं दवः नारायणपरं ज्ञानं नारायणपरागतिः नात्तपरं परमा यद्भवदा स्वरूपम् आनन्दमात्रम् अविकल्पम् अविद्धवर्चः पश्यामि विश्वसृजम् एकम् अविश्वमात्मन् भूतेन्द्रियात्मकामदस्त उपाशितोऽस्मि तद्वा इदं भुवनमङ्गलमङ्गलाय ध्यानेऽस्मनो दर्शितं त उपासकानां तस्मै नमो भगवते अनुविधेमदुभ्यं योग्नाददो नरकवाग्भै असत्प्रसङ्गैः हेतु तुरीयशृणाम्बुजगोषगन्धम् जिघ्रन्तिकर्णविव्रहिः श्रुतिवातनीतम् भक्त्या गृहीताचरणपरायश्च तेषाम् नायपैश्ची नात्तहृदयाम् बृहात् स्वपुंसाम् सस्वस्वरूपमहसैव निवृत्तयवेद मोहाय बोधस्नाय नमः परस्मै विश्वोद्भवस्थितिलयेषु निमित्तलीला राशाय ते नमिदं सक्रमेश्वराय यस्यावतारगुणधर्मविदम्बनानि नामानि ये अशुविगमे विवश्ता गृह्णन्ति ते अनेकजन्मसमलं सकसैव हित्वा शम्यान्ति यपावृतामदं तमजं प्रबद्धे यो वाहं स गृशश्च विभूष्वयं च क्षिति उद्भवप्रलयहेत्तव आत्ममूलं भित्त्वा त्रिपात्मवृद्धयेकपुरुप्रगृहस्तस्मै नमो भगवते भुवनधुर्माय त्रियन्मनुष्यबुबिनादिषु जीवयोनिषु आत्म इच्छा आत्मकृत्तसेतु परिच्छयायः रे मे निरस्तविषयोऽपि अवरुद्धदेहस्तस्मै नमो भगवते पुरुषोत्तमाय सोऽयं समस्तजगतां सुकृत्येकात्मा सत्त्वेन यन्मृदयते भगवान् भगेन तेनैव मे दृशम् अनुस्प्रसादत् यताहं सक्ष्यामि पूर्ववत् इदं प्रणत्तो प्रियोऽसौ एष प्रपन्नवरदो रम्यात्मशक्त्या यद्यत्करिष्यति गृहीत्तकुणावधारा तस्मिन् सविक्रमम् इदं सृजतोऽपि सेतो युञ्जिता कर्मसमलं सा यथा विजाह्याम्
नाभिहृदात् इह सतोऽम्बसि यस्य वंशो विज्ञानशक्तिरहमाशमनन्दशक्ते रूपं विचित्रमिदमश्च विवृणुतो मे मार्गशिष्टनगमश्च गिरामशर्घा स्वशादभ्रगर्णो भगवान् विवृद्धा प्रेमस्मितेन नयनाम्बुरुहं विजृम्भन् उत्ताय विश्वविजयाय च नो विषाधन् माध्याग्रापनतयात् पुरुषपुराणा तद्दाहुरक्षरं ब्रह्म सर्वकारणकारणं विष्णुधामपरं साक्षात् पुरुषश्च महात्मनः येषां नातुष्टो भगवान् यज्ञलिङ्गो जनार्दन तेषां शमो हि अपत्ताय यद्दात्मनादृता स्वयम् नमो नमस्ते किल मन्त्रदेवता द्रव्याय सर्वकृत्ये क्रियात्मने वैराग्यभक्त्या आत्मजयानुभाविता ज्ञानाय विद्यागुरवे नमो नमः स वै बडाव्रतस्मतिस्तवै सैते या कर्मणापारम् अपारकर्मणा यद्योगमाया गुणयोगमोगितं विश्वं समस्तं भगवन् विदेगिसं तस्मिन् प्रसन्ने सकलाशिषां प्रभो किं दुर्लभं दा विरलं लवात्मभिः अनन्यदृष्ट्या भजतां गुहाशयाः स्वयं विदधे स्वगतिं परम्पराम् तस्य त्वं तमश्वोन्दस्य दुष्पारस्याद्यपारकं सशक्तुर्जन्मनामन्ते लब्धं मे त्वदनुग्रहात् या आद्यो भगवान् पुंसां ईश्वरो वै भगवान् किला लोकशतमशान्दस्य चक्षुषूर्यैवोदितः अपि च दर्शनं सस्वत् सर्वलोकनमस्कृतं सन्दं मे श्रीकैश्वरे भृत्या अनुग्रहात् कातरं कीर्तन्यतीता यशसं पुण्यश्लोक यशस्करं ध्याये देवं समग्राङ्गं यावन्न चैव ते मनः सत्यविदं सत्यपरं त्रिसत्यं सत्यस्य योनिमिहितं सतस्ये सत्यस्य सत्यं मृतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपद्ये ॐ पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमदच्छरे पूर्णस्य पूर्णमाधाय पूर्णमेव अवशिष्यते ईशावाशमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन दैक्तेन वञ्चितामाकृता कश्यस्विद्धनं कुर्वन्येव ह्य कर्माणि युजिविजेशदं तमः समः एवं गवीनान्यत्रयोऽस्ति न कर्म लिप्यते नरे अशूर्यनामते लोक अन्तेन तमशावृता तांस्ते प्रत्याभिगच्छन्ति एकेश आत्महनो जनः अनेजदेकमनशो जव्यो नैनद्धेवा आप्नुवन् पूर्वमश्यत् तद्धावन्यानत्यतिष्ठत्तस्मिन्नात्वमत्तरीश्वरधाधी तद्देजुधन्नैजु दद्दूरे दद्दु अन्दिगे तदन्तरस्य सर्वस्य दद्दो सर्वस्याश्च बाहिर यस्तु सर्वाणि भूतानि आत्मनि एव अनुपश्यति सर्वभूतेषु चात्मानां ततो न विजुगुप्सते यस्मिन् सर्वाणि भूतानि आत्मैवाभूत् विजानतः तत्र को मोहाकाशोः एकत्वम् अनुत्पश्यतः शाबर्याः शुक्रमकायमवणं सस्नावीरं शुद्धम् अपापविद्धं कविमनिषी परिभो स्वयम्भो यादात्यतो वत्तान् वीरदात् शास्त्रभ्यसमाभ्यः अन्नं नमः प्रविशन्ति एविष्ट्याम् उपासते ततो भूय इव धेतमो यायु विद्यामृतः अन्यत्ते बाहुविद्यया अन्यत्ताहुरविद्यया इरेषु श्रमाधीरायामेनस्तत् सुसक्षिरे विद्यां च अविद्यां च यस्तद्वेदोऽप्यंशः अविद्यामृत्यं धृत्वा विद्यामृतमश्नुते अन्दं नमः प्रविशन्ते यशम्भूतिं पाश्रे ततो भूय इव धेतमो यायु सम्भूत्यामृतः अन्नदेवाहुसम्भवात् अन्नत्ताहुरसम्भवात् इति सुषमाधीराणामेनस्तत्प्रसक्षिरे सम्भूतिं च विनाशं च यस्तद्वेदोऽप्यंशः विनाशेनामृत्यं धृत्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्येष अभिहितमुहं दत्तं भूषणपावृणु सत्यधर्माय दृष्टये पूषण्ये कश्यमसूर्याभ्राजापत्या व्यूहारस्मिन् समूह तेजो यत्ते रूपं कल्याणतमं
तत्तेवश्यामि अशापुरुषो सोऽहमस्मि वायुर्निर्ममृतम् अधीरं वश्मान्तं शरीरम् ॐ गतो स्मर कृतं स्मर कृतो स्मर कृतं स्मर अग्निनय सप्तवताराय यस्मान् विश्वान् देवैनानि विद्वान् यूर्यस्मज्जुहुरानामेनो भूयस्तां ते नम युक्तिं विधेम वाजो वेहं मनसा क्रोधा वेहं जुह्वा वेहमुद्रपस्तवेहम् एधान् वेहान् यो विषहे धीराः सर्वामपि मां प्रतिं स शिष्यात् अद्याहारप्रयासश्च प्रज्वल्भो नियमाग्रह जनसङ्गस्य लौल्यं स सद्मे भक्तिं नश्यति उच्चाः निश्या धैर्या तत्तत्कर्म प्रवर्धना सङ्गत्याः सदो वृत्ते सद्मे भक्ति प्रसिदरि रादि प्रतिगृह्णादि गुह्यमाख्यादि पृच्छरि भुङ्क्ते बोधयते शैव सद्भिदं प्रतिलक्षणम् रेष्णेति यस्य गृहितं मनश्शाद्रिध्या दीक्षाशिषेत् प्रणत्यभिश्वभजन्दमीशं शुश्रूषभजन्न विज्ञमनन्यमन्या निन्दादिशूनिहृतम् इप्सिता सङ्गलब्ध्या दृष्टै स्वभावजनित अपशस्य दोषै न प्राकृतत्वभक्तजनस्य पश्येत् गङ्गावशां न खलु बुद्भुतपेन पङ्कै ब्रह्मद्रुवत्वम् अवगच्छति निधर्मैः स्यात्कृष्णनामसरितादिसीताव्यविद्या पित्तोपतप्तरस्नस्य न रोचिकानु किन्तौ आदरात् अनुदिनं खलु सैव जुष्टा स्वादिक्रमाद्भवति दग्धा मूलहन्त्री तन्नामरूपसरितादिसुकीर्तनानु स्मृत्यो क्रमेण रसना मनस्य नियोज्य तिष्ठन्वजे तत् अनुरागिजनानुगामि कालं नयेत् अखिलमिति उपदेशसारम् वैकुण्ठाजनितो वरामदुपरि तत्राभिरासोत्सवात् वेन्धारण्यमदारभारिरमनात् तत्रापि गोवर्धना राधाकुण्डमिकापि गोकुलपदे प्रेमामदात् लावनात् कुर्यातश्च विराजतो गिरितरेशेवं वेक्ति न कः कर्मिभ्यावरितो हरे प्रियतया वेक्त्युं ययुज्ञानिनस्तेभ्यो ज्ञानविमुक्तभक्तिपरमः प्रेमैकनिष्ठास्तरा तेभ्यस्ता पशुपालभङ्गजदशस्ताभ्यो अपि साराधिका प्रेष्टा तत्प्रत्ययं तदीयसरसितां नाश्येत् कः कृति कृष्णस्य उच्चैः प्रणय वसति प्रेयस्यभ्योऽपि राधा कुन्दं साश्य मुनिभिः अभिदस्तातृक् एव वेधायी यत्प्रेषेत् अपीलम् अशुलभं किं पुनर्भक्तिबाजा तत्प्रेमेरें सकृत् अपि शरासनात्तुरा विस्करोति हरे कृष्ण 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 हरे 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 राम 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 हरे हरे।